अस्तु मान्यः मङ्गलाचरणं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं स्तूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तु त्रिपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः नमः। स्वरप्रकरणस्य द्वादशः पाठः अस्माकं क्रमे प्रवृत्तः। इदानीं तावत् अग्रिमाणि सूत्राणि कानिचन पश्यामः। फिट् सूत्रेषु चतुर्थः पादः अधुना आरभ्यते। तत्र प्रथमं सूत्रं वर्तते शकटिः शकटयोरक्षरमक्षरं पर्यायेण इति। अर्थात् शकटि ह्रस्व इकारान्तः, शकटी दीर्घ ईकारान्तश्च, अनयोः द्वयोः प्रातिपदिकयोः अक्षरम् अक्षरं नाम प्रत्येकम् अक्षरं यदस्ति तत् पर्यायेण उदात्तं भवति इति। फिषोऽन्त उदात्तः इत्यस्य इत्यस्मात् फिषः उदात्तः इत्यनयोः अनुवृत्तिः भवति। तर्हि उदात्तं नाम उदात्तविधानं भवति। शकटिः शकटी। तर्हि अत्र एकवारं शकारोत्तरवर्ती अकारः उदात्तः भवति शेषनिघातः। तदनन्तरं ककारोत्तरवर्ती अकारः उदात्तः भवति शेषनिघातः। ततः एकवारं तकारोत्तरवर्ती इकारः भवति शेषनिघातश्च। एवमेव शकटि इति दीर्घान्तेऽपि अवगन्तव्यम्। एवञ्च आहत्य षड्विधानि रूपाणि अत्र भवन्ति स्वरभेदेन यथा पर्यायेण अत्र उच्यते इति भावः। स्पष्टम्? आं महोदय। हम्म। अग्रिमं सूत्रमत्र अस्ति गोष्ठजस्य ब्राह्मणनामधेयस्य इति। तत्र अक्षरमक्षरं पर्यायेण इति अनुवर्तते। सूत्रस्य अर्थः भवति ब्राह्मणनामधेयस्य नाम ब्राह्मणवाचकः यः गोष्ठजशब्दः नाम कस्यचित् ब्राह्मणस्य नामधेयवाचकः गोष्ठजशब्दः तस्यापि पर्यायेण तस्मिन् विद्यमानानां स्वराक्षराणामपि पर्यायेण उदात्तता भवति। गोष्ठजो ब्राह्मण। अत्र एकवारं गकारोत्तरवर्ती ओकारः उदात्तः भवति ततः शेषनिघातः। अपरत्र ठकारोत्तरवर्ती अकारः उदात्तः भवति ततः शेषनिघातः। ततः जकारोत्तरवर्ती ओकारः उदात्तः भवति ततः शेषनिघातः। एवं त्रीणि रूपाणि अत्र भवन्ति। ब्राह्मणस्य यदि नाम भवति तदा एव। अन्यत्र तु गोष्ठजः पशुः। गोष्ठे जातः गोष्ठजः तो गोष्ठात् जातः गोष्ठजः। गोष्ठः यत्र गावः बध्यन्ते स्थाप्यन्ते वा सः गोष्ठः भवति। तर्हि प्रकृते हा कृदुत्तरपदप्रकृतिस्वरेण अन्तोदात्तः कः गोष्ठज शब्दः यतः तत्र आम् गोष्ठ गोष्ठ इति शब्दात् तत्र जन धातोः डप् प्रत्यये गोष्ठज शब्दः सिद्धः भवति। सः प्रत्ययः च कृत् प्रत्ययः डप् प्रत्ययः। प्रत्ययः परश्च आद्युदात्तश्च नाम आद्युदात्तः इत्यनेन जकारोत्तरवर्ती अकारः उदात्तः भवति कृदुत्तरपद प्रकृति स्वरेण। अतः अन्तोदात्तता अस्य सूत्रस्य जायते। ततः शेषनिघातादिकं कृत्वा गोष्ठजः इति सिद्ध्यति। अतः ब्राह्मण भिन्नार्थे यथावत् स्वरव्यवस्था अवगन्तव्या। ब्राह्मणार्थे तु पर्यायेण अक्षरमक्षरम् उदात्तं भवति इति उक्तम् इति अत्रत्यः विशेषः। स्पष्टम्? आं महोदय स्पष्ट। हम्म।
अग्रिमं सूत्रं तत्र भवति एतज्जातं निपाताः आद्युदात्ताः इति अर्थः सरलः एव। नाम निपातसंज्ञकाः सन्ति ये शब्दाः येषां निपातसंज्ञा भवति ते आद्युदात्ताः भवन्ति इति सूत्रस्य अर्थः। पश्यामः अग्रे तत् सूत्रं कुत्र वर्तते। अस्ति खलु निपाताः आद्युदात्ताः अशीतितमं सूत्रं भवति। तर्हि सूत्रार्थः सरलः एव। स्वाहा इति निपातं वर्तते। तत्र अष्टाध्याय्यान् तावत् प्राग्रीश्वरान् निपाताः इत्यत्र बहवः निपाताः पठिताः। अतः प्रकृते अन्तोदात्तता या प्राप्ता आसीत् फिषोऽन्तोदात्तः तत् प्रबाध्य प्रकृते आद्युदात्तः नाम वकारोत्तरवर्ती अकारः आकारः यः अस्ति सः उदात्तः भवति तदा शेषनिघातः भवति स्वरितादिकं च भवति स्वाहा इति उच्यते। अतः निपातानां विषये आद्युदात्तविधानम् अस्ति। स्पष्टम्। आम् महोदय। एवमेव अन्येऽपि निपाताः द्रष्टव्याः उत्सर्गापवादव्यवस्था च अग्रे विचारणीया। अतः परीक्षायां स्वाहा इत्येव पृच्छेयुः इति नास्ति अन्यदपि प्रष्टुं शक्नुयुः कदाचित्। अस्तु। अपवादः अस्ति उपसर्गश्चाभिवर्जम् इति। नाम निपात उपसर्गाणामपि निपातसंज्ञा भवति खलु। आ, प्रादयः उपसर्गाः क्रिया योगे गतिश्च गतिसंज्ञा अपि भवति निपातसंज्ञा अपि भवति उपसर्गाणाम् उपसर्गान् विहाय हम्म, हाँ, हाँ, उपसर्गः च अभिवर्जम्। हाँ हाँ हाँ, एषः अर्थः कः नाम अभि शब्दं वर्जयित्वा अभिवर्जम्। हम्म, नाम उपसर्गाः अपि आद्युदात्ताः भवन्ति परन्तु अभि उपसर्गं त्यक्त्वा इति सूत्रस्य अर्थः। तदेव उक्तं वा अग्रे न उक्तं यतः स्पष्टः एव अस्ति अर्थः। तदेव अत्र पश्यन्तु अभिशब्दं वर्जयित्वा उपसर्गाः आद्युदात्ताः स्युः। तर्हि परापरापसम इत्यादिषु अभि इति एकं त्यक्त्वा अन्ये उदात्ताः भवन्ति सरलार्थः। अतः उपसर्गाः एव उदाहरणानि अस्य सूत्रस्य भवन्ति इति अस्ति। सम्यक्। आम् महोदय। अग्रे अस्ति एवादीनामन्तः इति सूत्रम्। अत्र पश्य एवादिनाम् एवादिः येषां ते एवादयः तेषाम् एवादीनाम् अन्तः इति प्रथमान्तः फिषोऽन्तोदात्त इति फिषः उदात्तः इति च अनुवर्तते। सूत्रस्य अर्थः भवति एवादीनाम् इति पाठः एवमादिनाम् अच्छा अच्छा नाम सूत्रार्थस्य पाठभेदः अपि दृश्यते एवमादिनाम् इत्यपि दृश्यते एवादिनाम् इत्यपि दृश्यते। नाम एवादिगणे पठिताः ये शब्दाः सन्ति तेषाम् अन्तः उदात्तः भवति निपातेषु नाम स्वरादिषु चादिषु वा अन्यत्र वा निपाताः पठिताः सन्ति खलु तत्र क्वचित् एवादिगणः अस्ति नाम एवादयः ये निपाताः सन्ति तेषाम् आद्युदात्तता न भवति अपि तु अन्तोदात्तता एव भवति इति। अतः एव एवं नूनम् इत्यादीनाम् अन्तः यः स्वरः सः उदात्तः भवति ततः शेषनिघातादिकं भवति। सहते पुत्रसूरिभिः इत्यपि एकम् उदाहरणमस्ति। सः शब्दः एवादिगणे मन्यते अथवा पठ्यते अतः एवादिनाम् अन्तः इत्यनेन प्रकृते अन्तस्य तत्र हकारोत्तरवर्ती यः अकारः अस्ति सः उदात्तः भवति सः इत्यत्र ततः शेषनिघातः। तर्हि एतत् स्वरितचिह्नं न भवेत् अत्र एतत् चिह्नं दोषेण अत्र जातमस्ति इति चिन्तयामि अहम्। अतः पाठभेदः तथा नास्ति यतः सः इति निपातः से अन्तोदात्तता भवति ततः शेषनिघातः अत्र अनुदात्तता स्यात्।
अनुदात्तं पदमेकवचनम् इत्यनेन अतः इमानि उदाहरण उदाहरणानि अवगतानि। आम् महोदय अवगतम्। हम्म। अग्रे कथयति षष्ठस्य तृतीये नाम अष्टाध्याय्याः षष्ठाध्यायस्य तृतीयपादे सहस्य सस्संज्ञायाम् इति सूत्रं पठितम् इति प्रकरणे सः शब्दः आद्युदात्तः इति प्राञ्चः नाम केचन प्राचीनाः आचार्याः सः शब्दम् आद्युदात्तं कथयन्ति तच्चिन्त्यं तन्न युज्यते यतः एवादिनाम् अन्तः इत्यनेन तस्य तत्र अन्तोदात्तता वर्तते अतः आद्युदात्तता तु न सम्भवति खलु तत्तु चिन्त्यम् एव नाम कथं तद् इति द्रष्टव्यम् इति प्राचीनैः आचार्यैः यदुक्तं तत्र चिन्तनम् इतोपि करणीयं शास्त्रविरुद्धमिति भासते इति अत्र किञ्चित् समन्वयनम् एषः कृतवान् सम्यक्। आम् महोदय। अग्रे अस्ति वाचादीनाम् उभयावुदात्तौ हा, वाचादीनाम् उभयावुदात्तौ इति तर्हि एतत् सूत्रं किं कथयति वाचादिगणे ये शब्दाः पठिताः सन्ति तेषु शब्देषु तत्र प्रायः द्व्यचकाः एव शब्दाः सन्ति उभौ उदात्तौ भवतः इति नाम पर्यायेण न पर्यायेण न युगपत् द्वौ अपि उदात्तौ भवतः उभौ ग्रहणम् अनुदात्तपदमेकवर्जम् इत्यस्य बाधाय नाम अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः न स्यात् तथा युगपद्वावपि तत्र स्वरौ वाचादिगणे पठितयोः शब्दयोः स्वरौ शब्देषु वाचादिगणे पठितेषु शब्देषु तत्र द्वयोः अपि स्वरयोः उदात्तता विधीयते इत्यस्ति विषयः पाठभेदः अपि अस्ति वावादीनाम् उभौ धातौ इत्यपि दृश्यते अतः वाव अथवा वाच इति वा पाठः अथवा कथञ्चित् वा पाठः स्यात् नाम द्वयोः अपि उदात्तता एतेन सूत्रेण भवति इति भावः स्पष्टम् ज्ञायते मन्यः श्रूयते मम शब्दः हा, सम्यक् तर्हि अग्रिमं सूत्रं पठामि चादयो अनुदात्ताः इत्यस्ति अत्रैव पश्यन्तु चादयो अनुदात्ताः हम्म? नाम चादिगणे पठिताः ये सन्ति शब्दाः ते अनुदात्ताः भवन्ति इति सूत्रस्य अर्थः स्पष्टं नाम सूत्रार्थः स्पष्टः एव अस्ति च वा ह अह इत्यादयः शब्दाः सन्ति तेषु विद्यमानाः स्वराः अनुदात्ताः भवन्ति इति एतस्य अर्थः यथा च इत्यत्र विद्यमानः अकारः अनुदात्तः तावदेव स्पष्टम् अस्तु म्यूट् म्यूट् अस्ति भवति भवतु शृण्वती स्यात् कदाचित् महोदय श्रूयते खलु मम आम् शब्दः इत्युक्तवती उक्त्वा तत्र म्यूट् अस्तु कृते। अस्तु अस्तु आम् सम्यक् श्रूयते। सम्यक् सम्यक् अग्रिमः अग्रिमं सूत्रमस्ति यथेति पादान्ते तत्र उक्तम् अत्र पश्यतु यथेति पादान्ते नाम यथा इति शब्दः यदि पादस्य अन्ते भवति तदा तस्यापि सर्वे शब्दाः अनुदात्ताः भवन्ति उदाह्रियते तन्नेमि तन्नेमि मृभवो यथा तर्हि अत्र मन्त्रांशस्य पादान्ते यथा इति शब्दः प्रयुक्तः वर्तते एषः अनुदात्तः भवति सर्वानुदात्तता भवति अतः अनुदात्तचिह्नानि अपि अत्र स्थापनीयानि यथा इति पादान्ते किं पादान्ते एव भवति अन्यथा न भवति यथा नो अदितिः करत् इत्यत्र यथा शब्दः पादस्य आरम्भे अस्ति अतः यथा इत्यत्र सर्वानुदात्तता न जाता अपि तु अन्तोदात्तता एव जाता भिषोन्तोदात्तः इत्यनेन इति भावः स्पष्टम् अग्रे पश्यन्तु महोदय हा। अग्रे अस्ति प्रकाराद्विरुक्तौ परस्यान् प्रकारादिद्विरुक्तौ परस्यान्तौ उदात्तः इति उच्यते
किं कथयति नाम प्रकारादिद्विरुक्तुः द्विरुक्तिः का अस्ति अष्टाध्याय्यां तत्र प्रकारे गुणवचनस्य इति सूत्रेण द्वित्वम् उच्यते केषाञ्चन शब्दानां। हम्म। तर्हि तत्र यस्य द्वित्वम् उक्तं वर्तते तस्मिन् यः द्वितीयशब्दः अस्ति तस्य अन्तिमः उदात्तः भवति इति सूत्रस्य अर्थः भवति पटुपटुः। अत्र पटुशब्दस्य प्रकार प्रकारे गुणवचनस्य इत्यनेन द्वित्वं भवति। अतः द्वितीयः यः पटुशब्दः तत्र टकारोत्तरवर्ती उकारः तत्र उदात्तः भवति। ततः शेषनिघातेन अत्र अन्ये त्रयः स्वराः अनुदात्ताः भवन्ति। स्पष्टम्। अन्तिमं सूत्रम् अस्ति शेषं सर्वमनुदात्तम् इति। हा, नाम शेषं नित्यादि द्विरुक्तस्य परमित्यर्थः। नाम प्रकारे गुणवचनस्य इति सूत्रेण अष्टाध्याय्यां यद्वित्वम् उच्यते तत्सूत्रं विहाय अन्यैः नित्यवीप्सयोः इत्यादिभिः सूत्रैः यद्वित्वम् उक्तं तत्र तु सर्वमपि अनुदात्तं भवति इति भावः। तर्हि तत्र उदाहरणमुच्यते प्रप्रायं दिवे दिवे। तत्र दिवे दिवे इति दिवे शब्दस्य नित्यं वीप्सयोः इत्यनेन द्वित्वम् उच्यते। अतः अत्र तु किम् अस्ति नाम परतः विद्यमानस्य शेषं सर्वं नाम सर्वमपि अत्र अनुदात्तं भवति इत्युच्यते। तर्हि नाम अपरत्र विद्यमानस्य तर्हि दिवे द्वितीयं यदस्ति तत्र दकारोत्तरवर्ति इकारः वकारोत्तरवर्ति एकारः एतदुभयम् अनुदात्तं भवति। तदा उदात्तादनुदात्तस्य स्वरित इत्यनेन द्वितीयदकारात् परतः विद्यमानस्य इकारस्य इकारः यः अस्ति सः स्वरितः भवति इति अत्र विषयः। स्पष्टम्। महोदय महोदय तत्र मध्ये भवतां ध्वनिः न श्रुता। एवं वा। तत्र दिवे दिवे इत्यस्मिन् स्थले तत्र भवद्भिः अङ्कनं कृतं तत्र हा हा तदा तत्र दिवे दिवे इत्यत्र किम् अस्ति नाम शेषं सर्वम् अनुदात्तमिति सूत्रं किं कथयति प्रकारे गुणवचनस्य इति सूत्रं विहाय अष्टाध्याय्याम् अध्याये द्वित्वसम्बद्धानि यानि अन्यानि सूत्राणि सन्ति प्रकारे गुणवचनस्य इति सूत्रात् भिन्नानि यानि सूत्राणि सन्ति तैः सूत्रैः विहितं यद्द्वित्वं येषां शब्दानां द्वित्वं श्रूयते खलु। आं महोदय तेषु शब्देषु यद् द्वितीयः भागः अस्ति आम्रेडितसंज्ञकः तस्य सर्वानुदात्तता भवति इति एतस्य सूत्रस्य अर्थः। अतः दिवे इत्येतस्य शब्दस्य द्वित्वं भवति नित्यवीप्सयोः। द्वित्वे सति द्वितीयः यः दिवे इति शब्दः तस्य सर्वानुदात्तता भवति। तथा उदात्तादनुदात्तस्य स्वरितः इत्यनेन दकारोत्तरवर्तीकारः स्वरितः जायते इति अत्र कार्यम्। आं महोदय अवगतम्। इति शान्तनवाचार्यप्रणीतेषु फिट्सूत्रेषु तुरीयः पादः सम्पन्नः अपि च फिट्सूत्राणि अपि अत्र नाम सम्पन्नानि भवन्ति इति अस्ति विषयः। तर्हि अस्तु अद्य भवत्याः अपि कार्यं किमपि अस्ति इत्युक्तं खलु तर्हि पर्याप्तम् अद्य। हरिः ओम्। आं महोदय आम् इति उक्तवती तत्र अस्तु मध्ये मध्ये हा भवते अस्तु श्रूयमाणः मङ्गलं नास्ति कुर्मः। इति मम श्रौत्रार्हन्ति च निर्मुन्निर्महर्षिभिर्हरिं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुरपञ्चमाध्यायवर्धिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः शुभरात्रिः नमः।